वृषभरूपी परमात्मा नारायणभट्टाद्रिः महान् पण्डितः ज्ञानी भक्तः च। तेन रचिते नारायणीयकाव्ये भक्तेः पराकाष्ठा प्रकाशिता वर्तते। तथैव ज्ञानस्य अपि। तीव्रगदात् निजगुरुणा मुक्तिः प्राप्यताम् इति कामेन तत्कष्टं स्वस्मिन् भावितवान्। ततः असह्यं बाधनं सहमानः वेदनायाः मुक्तिं प्रार्थयमानः गुरुवायुपुरे भगवतः सन्निधौ श्रीमद्भागवतस्य सारांशरूपेण एतत् काव्यम् अरचयत्। शतेन दशकैः निबद्धे अस्मिन् प्रतिश्लोकं भगवन्तं प्रकीर्तयन् भक्तकविः असौ मध्ये मध्ये मम कष्टं न लक्ष्यते किम् इति योजयति, येन तस्य शारीरिकक्लेशस्य गौरवम् अस्माभिः ज्ञायते। एतस्य काव्यस्य अन्तिमं दशकम् अग्रे पश्यामि इति पदाभ्याम् आरभ्यते। अत्रत्यानां श्लोकानां स्फुटसौन्दर्यं निरूपयति यत् कवेः भक्तिः कृष्णम् एव वशीकृत्य तत्पुरतः साक्षात् कारयति इति। तादृशः अनुत्तमः महोपासकः नारायणभट्टाद्रिः। अग्रे पश्यामि तेजो निबिडतरकलायावलीलोभनीयम् पीयूषाप्लावितोऽहं तदनु तदुदरे दिव्यकैशोरवेषम् तारुण्यारम्भरम्यं परमसुखरसास्वादरोमाञ्चिताङ्गैः आवीतं नारदाद्यैर्विलसदुपनिषत्सुन्दरीमण्डलैश्च इति शततमदशकस्य प्रथमः श्लोकः। तादृशे महापुरुषे अपि आसुरीभावाः जायन्ते इति तज्जीवकथायाः घटनाः बोधयन्ति। गुरुवायुपुरमन्दिरे कश्चन उत्सवः प्रचलति। पूजां समाप्य भक्ताः उत्सवमूर्तिं प्राङ्गणवलनाय गर्भगृहात् बहिः आनेतुं प्रवृत्ताः। तावता बहिः जनाः गुरुवायुरप्पा शरणम् इति शरणागतिं भक्तिपारवश्येन जोघुष्यन्ते। एकस्मिन् पार्श्वे मञ्चे सामाजिकप्रमुखाः, कलाश्रेष्ठाः, ज्ञानवृद्धाः च गौरवासनानि अलङ्कुर्वन्ति। तेषु नारायणभट्टाद्रिः अग्रगण्यः सन् नारायणीयं प्रवदति। पार्श्वे पून्दानं नाम भक्तः उपविष्टः। इदानीं तत् कविविषये किञ्चित्। पून्दानकविः औपचारिकतया अशिक्षितः, तथापि गुरुपवनपुरीशस्य परमभक्तः। निजपुत्रस्य मरणं तच्छैशवे एव सञ्जातं। पुत्रशोकातुरः अपि बालकृष्णे सति विलापः क्व इति कविताम् अरचयत्। ज्ञानपाननामकं तस्य काव्यं मलयाळभाषया रचितम्। असंस्कृतकाव्यम् इत्यस्मात् संस्कृतपण्डितः नारायणभट्टाद्रिः तत् परिशीलनं निराकरोत्। तथैव पून्दानकवेः प्रश्नानाम् अपि साधुत्वम् अगणयन् सावहेलम् उत्तरं ददाति स्म। इदानीम् उत्सवमूर्तौ प्रस्थितायां नारायणभट्टाद्रिसमीपस्थः पून्दानकविः ध्यानावस्थायां किमपि विलपति। सावधानतया सावधानतया अवनमय्य नीचीकृत्य इति पदानि श्रूयन्ते तन्मुखात्।
उत्सवमूर्तिदर्शनकाङ्क्षी भट्टाद्रिः अक्षमया पार्श्ववर्तिनं लपन्तं पश्यति। तन्मध्ये उत्सवमूर्तिवाहकाः मूर्तिं बहिः आनेतुम् अशक्ताः। सर्वे भक्ताः सालङ्कारां मूर्तिं द्वारस्य औन्नत्यात् लघ्वीम् एव पश्यन्ति। वस्तुतः तु मूर्तिवाहकाः बहिरानयने असफलाः। पून्दानकविः तु इदानीं लपनम् अनुवर्तयति। सर्वं साधु। विषाणौ एव किञ्चित् उपरिस्तः किञ्चित् नीचीकृत्य आनयत इति ध्याने मग्नः भणति। कोलाहलः अत्र तत्र आरभ्यते। प्रधानार्चकः गर्भगृहात् क्रन्दन् धावन् च बहिः आगच्छति। इत्थं निवेदयति च। मम गुरुवायुपुरेशः वृषभः सन् गर्भगृहे स्थितः मामादिशति। येन रूपेण मम प्रियतमः भक्तः पून्दानकविः मां ध्यायति तदेव रूपम् अहं धरामि अधुना। तं नमस्कुरु इति। इदम् उक्त्वा अर्चकः तस्य कवेः पुरतः साष्टाङ्गनमस्कारं करोति। एतत् पश्यन् शृण्वन् च भट्टाद्रिः पूर्वतनघटनां स्मरन् आश्चर्यचकितः लज्जाभिभूतः च भवति। वयं तां घटनां पश्याम। अशिक्षितः पून्दानकविः पण्डितं भट्टाद्रिं सविनयं ध्यानविषयकसन्देहानां निवारणं प्रार्थितवान्। ध्यानसमये कदाचित् कृष्णस्य वेणुः एव दृश्यते, कदाचित् नेत्रे एव, पुनः कदाचित् पादौ एव दृश्येते। मया कथं ध्यातव्यं येन कृष्णः पूर्णतया आविष्कृतः भवेत् इति। एतत् आकर्ण्य असंस्कृतज्ञः कथं वा उपदेशम् अवगच्छेत् इति चिन्तयन् भट्टाद्रिः कृष्णं वृषभरूपेण ध्याय इति यथाभ्यासम् अवदत्। ज्येष्ठवाक्यं वेदवाक्यं मन्यमानः पून्दानकविः भगवन्तं वृषभरूपिणम् अध्यायत्। श्रीकृष्णः अपि सानन्दं वृषभः भूत्वा वेणुं वादयन् नृत्यञ्च पङ्काङ्कितः पूर्णरूपेण तस्य नेत्रयोः पुरतः आविरभवत्। रुक्मिणी सत्यभामादयः पत्न्यः सर्वाः गोपिकाः च गावः अभवन्। सामान्याः तु एतां दिव्यभूमिकाम् अनुभवितुम् अशक्ताः। क्लेशः नाम प्राङ्गणवलनाय प्रस्थितस्य अद्भुतवृषभस्य विषाणौ किञ्चिदिव द्वारात् उन्नततरौ, अतः भगवल्लीलया विघ्नः आपातितः। एतया घटनया कस्यचित् भक्तस्य महिमानं तदज्ञानं ज्ञापयति गुरुपवनपुरपालः बालकृष्णः।